अत कालभैरवाष्टगं देवराज सेव्यमाणभावनाग्रिबङ्गजं प्यालयं च श्रूत्रमिन्तु शेखरं गृभागरं नारदादियोगिवृन्दवन्दिदं दिगम्बरं काशिकापुरादिनादकालभैरवं भजे भानुकोडिपाश्वरं परम् नीलकण्डमीप्सिदार्थतायगं त्रिलोक्षणं कालकालमम्बुजाक्षमक्षचूलमक्षरं काशिका भजे शूलतण्डपाशतण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवं प्रियं भजे भुक्तिमुक्तितायकं प्रचस्तचारुविक्रहं भक्तवक्षलं शिवं समस्तलोकविक्रहं विनिक् वनन्मनोग्नखेमकिङ्किनीलशत्कडिं काशिकापुरादिनाथकालभैरवं भजे धर्मसेदुपालकं द्वधर्ममार्गनाशकम् कर्मपाशमोचघं स्वशर्मतायघं विभुं स्वर्णवर्णचेशपाशोभिताङ्गमण्डलं काशिका पुरादिनादकालभैरवं भजे रत्नपादुगप्रभप्रामपादयुग्मघं निरञ्जनम् मृत्युदर्पणाशनं करालडंष्टमोषणं काशिकापुरादिनादकालभैरवं भजे अट्टघासभिन्नपद्मसण्डकोशसन्दिं दृष्टिपाडनष्टभावलमुक्रशासनम् अष्टसित्तितायघं कबालमालिकन्दिरं काशिकापुरादिनादकालभैरवं भजे भूदशङ्गनायकं विशालकीर्तितायकं काशीवाशलोकपुण्यपापशोधं विभुं निधिमार्ककोविदं पुरातनं जगत्पदिं काशिका पुरादिनादकालभैरवं भजे कालभैरवाष्टगं पडन्दिये मनोकरणं ज्ञानमुक्तिशादगं विचित्रपुण्यवर्तनं शोकमोघदैन्यलोभकोपदाबनाशनं शोकमोघदैन्यलोभको ते प्रियान्ति काल भैरवाङ्गरि षण्निधं ध्रुवं ते प्रियान्ति काल ध्रुवं काशिका भजे काशिका भजे कालभैरवं भजे कालभैरवं भजे ओ